अनन्तकोटि रवा ब्रह्म रुद्रेन्द्रादिवन्द्य भक्तवत्सल भवरोगवैद्य शरणागतवज्रपञ्जर आपद्बान्धव अनाथबन्धो अनिमित्तबन्धो पतितपावन महारोगनिवारण महादुरितनिवारण महाबन्धविमोचन भयकृद्भयविनाशन कृपावारिधि देवदेवोत्तम देवशिखामणि कपटनाटकसूत्रधार नित्य सत्यसङ्कल्प मुक्तामुक्तनियामक मोक्षधर सुवै वैकुण्ठविहारि त्रिधाम त्रिगुणवर्जित जगज्जन्मादिकारणजगत्पते जगदत्यन्तभिन्न जगदीश जगदुद्धार जगत्स्वामी जगद्विलक्षण जगन्नाथ विराट विराटमूर्ति हे मंगलांग हे शुभांग पर मूर्ति कोमला वादिरूप अजादिरूप विश्वादिरूप आत्मादिरूप अनिरुद्धादिरूप अन्नमयादिरूप अनेकमन्त्रप्रतिपाद्य सर्वसारभोक्त अष्टैश्वर्यप्रदात ॐकारशब्दवाच विशिष्टतारतम्यवाच अनन्तानन्तशब्दवाच अनुमहद्रूप शङ्खचक्रपिताम्बरधारि कमलाक्ष भूषित सुवर्ण वर्ण नवरत्न कुंडल धारी कस्तूरी श्रीगंधलेपन शोभित कामधेनु श्रीवत्सलाञ्छ कल्पवृक्ष चिन्तामणि चिराब्धिशायि शेषशायि वटपत्रशायि खगवाहन देशकालगुणातीत अनन्तब्रह्म अनन्तशक्ति अनन्तमूर्ति ಅನಂತ ಕೀರ್ತಿ ಪುರಾಣ ಪುರುಷೋತ್ತಮ ಅಕ್ರೂರವರದ ಅಂಬರೀಷ ವರದ ನಾರದ ವರದ ಪ್ರಹ್ಲಾದ ವರದ ಗಜೇಂದ್ರ ವರದ ಮುಚುಕುಂದ ವರದ ಧ್ರುವ ವರದ ವಿಭೀಷಣ ವರದ ಪುಂಡರೀಕ ವರದ ಪರಾಶರ ವರದ ಕುಲಾಲ ಭೀಮ ಸಂರಕ್ಷಕ ಪಾರ್ಥ ಸಾರಥಿ ಪಾಪ ವಿದೂರ ಅರಿಜನ ಪ್ರಚಂಡ ಚಾಣೂರ ಮಲ್ಲ ಮುಷ್ಟಿಕಾಸುರ ಮರ್ದನ ಕಾಳಿಂದಿ ಕೂಲವನ ಕಂಠೀರವ ಮದನಗೋ षोडशसहस्र गोपिका प्रीतिविलास अहल्याशापविमोचन द्रौपदी अभिमान रक्षक दुष्टजनमर्दन शिष्टजनपरिपालन परिपालन मुकुन्द मुरा दैत्यकुलसंहार क्षात्रकुलान्तक सोमकासुरान्तक हिरण्याक्ष हिरण्यकशिपुसंहार रावणकुम्भकर्णमर्दन शिशुपाल दन्तवक्त्र शिरच्छेदन प्रभुकुलोद्भव दशरथ सिन्धुरवरद सीतापते श्रीरामचन्द्र यदुकुलोत्पन्न यदुकुलोद्धारी यदुकुलतिलक यदुकुलश्रेष्ठ वसुदेवदेवकीर्नन्दन यशोदाकन्द वृन्दावनवासि गोपकुमार गोकुलद्वारकावास गोवर्धनोद्धारी कालीयमर्दन पाण्डवबन्धो पाण्डव पाण्डवप्रिय सुदामसख रुक्मिणीवल्लभ सत्यभामाप्रिय गोपीजनजार, जार नवनीतचोर गोपालकृष्ण गङ्गाजनक प्रयाग माधव काशीबिन्दुमाधव पम्पापती गुलगङ्गि माधव रामेश्वर सेतु माधव बदरीनारायण श्रीरङ्गनाथ वड्डिजगन्नाथ ವಡ್ಡಿ ಜಗನ್ನ ಉಡುಪಿ ಶ್ರೀಕೃಷ್ಣ ಮೇಲುಕೋಟೆಯ ಚಲುವರ ಚನ್ನಿಗರಾಯ ಚಂಡಿಗಾರಾಯ ಅಹೋಬಲನರಸಿ श्रीशैलवास अरुणाचलनिलया वृषभाचलविहारि अनूतशयना दर्भशयन कपिलहयग्रीव दत्तात्रेय सिंसुम्तरी मम स्वामी सर्वस्वामी जगदौतरिया जगदीश प्रणेश द्विजिपमृेश श्रीरमण भो रमण दुर्गारमण श्रीलक्ष्मीवेङ्कटरमण भारती रमण मुख्यप्राणान्तर्गत सीतापते श्रीरामचन्द्राय साक्षात् मन्मथ मन्मथ हरिविठल पुण्डरीकवरद पाण्डुरङ्गविठल पुरन्दरविठल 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 अनन्तकोटिब्रह्माण्डनायक रवा ब्रह्म रुद्रे अक्तवत्सल भवरो